मूल प्रमाणाय विष्णो रमित तेजसे आद्याय सर्व वेदानां ऋग्वेदाय नमो नमः। ओम श्री गुरुभ्यो नमः। हरिः ओम। चित्रं देवानां उदगादनी कञ्चक्षुर् मित्रस्य वरुणस्याग्नेः आप्राद्यावा पृथिवी अंतरिक्षं सूर्य आत्मा जगात स्पष्टश्च सूर्यो देवी मुषसंरोचमानां मरियो न जोषामभ्येति पश्चात् यत्रानरो देवयन्तो युगानि वितन्वते प्रति भद्राय भद्रम् भद्रा अश्वा हरितसूर्यस्य चित्रा एतद्वा अनुमाद्या सह नमस्यन्तो दिव आपृष्ठमस्थपरिद्या वा पृथिवीयन्ति सत्यः तत्सूर्यस्य देवत्वं तन्माहित्वं मध्याकर्तोर्मिदातं सञ्जाभार यदेतयुक्त हरितस्तथस्थादाद्रात्रीवासस्तनुते सिमस्मै तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपं तेणुतेज्योरुपस्थे अनन्तमन्यदृषादस्य पादः कृष्णमन्यद्धरितः सम्भारन्ति अद्यादेवा उदिता सूर्यस्य निरम्हासः पिबृता निरावद्यात् तन्नो मित्रो वरुणो मामहन्तामुदेति सिन्धुः पृथिवी उदद्यौः बिभ्राजृहत्पीपतु सौम्यं मध्वाजुर्दधद्यज्ञपातामभिस्कृतम् वाताजूतो यो अभिरक्षादित्मना प्रजाः कूपोषपुरुधा विराजति बिभ्राजृहत्सुभेतं वाजसातामन्धर्मं दिवो धरुणे सत्यमर्पितम् अमित्रः रुद्रः तस्युहन्तामं ज्योतिर्जज्ञे असुरः सापत्नः इदं श्रेष्ठं ज्योतिषां ज्योतिरुत्तमं विश्वजिद्धा न जिदुच्यते बृहते विश्वभ्राध्राजो महि सूर्यो दृश उरुपप्रथेतहोजो अच्युतं बिभ्राजं ज्योतिषा स्वा अरगच्छोरोचनं दिवः येनेमा विश्वा भुवानान्याभृता विश्वकर्मणा विश्वदेव्यावता ॐ श्रीसूर्यनारायणस्वामिने नमः।